पाताननभस्तलान्तभुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेऽम् दुवान्तामृतैः आस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाम् जवेत् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् आपाता नभस्तलान्त भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमूलिविलसत्पूर्णेऽन् दुवान् तामृतैः आस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाम् जपेत् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् आपाता न भस्तलान्तभुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेऽम् दुवान्तामृतैः आस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाम् जवेत् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् आपादानभस्तलान्त भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेऽम् दुवान् तामृतैः आस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकान् जपेत् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् आपाता न भस्तलान्त भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमूलिविलसत्पूर्णेऽम् दुवान् तामृतैः आश्लोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकान् जगेत् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् आपाताडनभस्तलान्त भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमूलिविलसत्पूर्णेऽन् दुवान् तामृतैः आस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाम् जपेत् ज्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् आपातालनभस्तलान्त भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेऽम् दुवान्तामृतैः आस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाम् जगेत् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् आपाता न भस्तलान्त भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेऽम् दुवाम् तामृतैः आस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकान् जपेत् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् आपाता नभस्तनान्तभुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमूलिविलसत्पूर्णेऽन्धुवान् तामृतैः आस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाम् जपेत् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् आपातालनभस्तलान्त भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमूलिविलसत्पूर्णेऽन्धुवान्तामृतैः आस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाम् जेत् जाये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् आपाता नभस्तलान्त भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेऽम् दुवान् तामृतैः आस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाम् जेत् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम्